सार्थास्यां यजयत गुर्विणीति वाणी वर्धिष्ठुर्भुवन गुरुः यतो विवेश अंगानामथ कृशताम् विलोक्य लोकः क्षीणत्वं भुवि बुबुधे परेषु भावी सार्था अस्यां व्यजयत गुर्विणी इति वाणी वर्धिष्णुः भुवन गुरुः यतः विवेश अंगानाम् अथ कृशतां विलोक्य लोकः क्षीणत्वं भुवि बुबुधे परेषु भावी इति पदविभागः। तो पूर्वतनश्लोके उक्तमस्ति आर्याम्बा गर्भं दधार गर्भं धृतवती आर्याम्बा इत्युक्ते सा गर्भवती जाता इत्यर्थः। आर्याम्बा गर्भिणी जाता। गर्भिणी इत्यर्थे संस्कृते अन्यः एकः शब्दः अस्ति गुर्विणी इति शब्दः। अत्र अस्ति पश्यन्तु गुर्विणी। इदानीम् आर्याम्बा गुर्विणी जाता इति एका वाणी एकं वचनम् आगतम्। किमिति आर्याम्बा गुर्विणी अस्ति इति वाणी। तो गुर्विणी शब्दस्य कः अर्थः? गर्भिणी इत्यर्थः। तो कविः वदति अस्यां गुर्विणी इति वाणी सार्था व्यजयत। एतस्याम् आर्याम्बायां गुर्विणी इति वचनं यदस्ति तद् सार्थकमभवति। इत्युक्ते गुर्विणी शब्दस्य अन्योपि अर्थः अस्ति। एकः अर्थः गुर्विणी इत्युक्ते गर्भिणी इत्यर्थः। अन्योपि अर्थः अस्ति। यथा इदानीं धनम् अस्य अस्ति इति धनी, गुणः अस्य अस्ति इति गुणी पुल्लिङ्गे, धनम् अस्याः अस्ति इति धनिनी भवति, गुणाः अस्यां सन्ति इति गुणिनी भवति। तद्वदेव गुरुः अस्य अस्ति इति गुर्वी इति भवति। यस्य कस्यचित् समीपे गुरुः अस्ति चेत् सः जनः गुर्वी भवति। किन्तु गुरुः अस्याम् अस्ति चेत्, यस्यां कस्याचित् महिलायां गुरुः अस्ति चेत् सा का भवति? गुर्विणी भवति। एतेन क्रमेण धनी धनिनी तद्वत् गुर्वी गुर्विणी। गुर्विणी इति स्त्रीलिङ्गशब्दः। गुर्विणी शब्दस्य अर्थः कः इति चेत् गुरुः अस्याम् अस्ति, यारल्लि गुरुः इद्दानो सा गुर्विणी भवति। इदानीं सा गुर्विणी इति प्रथमः अर्थः यः अस्ति सा गर्भिणी अस्ति इति अर्थः अस्ति एव। द्वितीयं गुरुः अस्याम् अस्ति इति गुर्विणी इत्यपि सार्थकम् अभवत्। किमर्थम् इति चेत् वर्धिष्णुः भुवनगुरुः यतः विवेश। इदानीम् अस्याः उदरं कः प्रविष्टवान् अस्ति इति चेत् गुरुः। कः गुरुः इत्युक्ते भुवनगुरुः। सम्पूर्णस्य भुवनस्य गुरुः भविष्यत्काले यः भविष्यति शङ्कराचार्यः। भुवनगिरुः गुरुः अस्याः उदरं प्रविष्टवान् अस्ति। अतः सः अपि वर्धिष्णुः। वर्धिष्णुः नाम वर्धनशीलः। वर्धिष्णुः वर्धनशीलः, यस्य स्वभावः एव वर्धनं सः। वर्धिष्णुः भुवनगुरुः अस्याः उदरं प्रविष्टवान् अस्ति। अतः इदानीं सा गुरुः अस्याम् अस्ति इति गुर्विणी इति शब्दस्यापि सार्थकताम् आनीतवती। गुर्विणी शब्दस्य अर्थद्वयमपि मनसि स्थापनीयम्।
प्रथमं गुर्विणी इत्युक्ते गर्भिणी इत्यर्थः। द्वितीयवारं गुर्विणी इत्युक्ते गुरुः अस्याम् अस्ति इति गुर्विणी। तस्यां गुरुः कथमस्ति इति चेत् तस्याः उदरे गुरुः प्रविष्टवान् अस्ति। कः गुरुः? भुवनगुरुः। सः शिशुरूपेण तस्या उदरं प्रविष्टवान् अस्ति। सः कीदृशः? वर्धिष्णुः अस्ति। अतः वर्धिष्णुः भुवनगुरुः यतः विवेश, अतः गुर्विणी इति वाणी अस्यां सार्था व्यजयत। अत्र व्यजयत इत्यस्य अभवत् इति अर्थः वक्तव्यः। अतः सः अर्थः अपि अत्र सार्थकः जातः। अग्रे तस्याः आर्याम्बायाः उदरं वर्धमानमस्ति, गर्भिणी किल, अतः वदति अङ्गानामथ कृशतां विलोक्य। उदरं वर्धमानमस्ति, अङ्गानि सर्वाणि कृशानि जायमानानि सन्ति। गर्भिण्याः महिलायाः तथा लक्षणं भवति। उदरं वर्धते, अन्यानि अङ्गानि क्षीयन्ते। अतः अङ्गानां कृशतां विलोक्य अन्यानि अङ्गानि कृशानि अभवन्यत् तत् दृष्ट्वा, विलोक्य दृष्ट्वा, लोकः किम् अचिन्तयत्? लोकः बुबुधे, बुद्धवान्, ज्ञातवान्। लोकः एवं ज्ञातवान्। किं ज्ञातवान् इति चेत् भुवि परेषु क्षीणत्वं भावि। एतत् किं सूचयति इति चेत् तस्याः अङ्गाङ्गानि क्षीणानि अभवन्। एवमेव भविष्यत्काले, भावि नाम भविष्यत्काले किं भविष्यति इति चेत् परेषु, परे नाम शत्रवः इत्यर्थः। शत्रवः नाम एतस्य विरोधिनः। विरोधिनः ये सन्ति तेषामपि क्षीणत्वं भवति इति सूचयति। शङ्कराचार्यः यस्य तत्त्वस्य प्रतिपादनं करोति तस्य तत्त्वस्य विरोधिनः ये सन्ति तेऽपि क्रमशः क्षीणतां गच्छन्ति इति सूचयति इव तस्याः शरीरं कृशम् अभवत्। इदानीं तस्याः उदरं वर्धमानमासीत्। किमर्थं कारणम् इति चेत् गुरुः अस्याम् अस्ति। अङ्गानि क्षीयमाणानि अभवन्। अङ्गानि क्षीयमाणानि सन्ति इति कस्य सूचकम् इति चेत् भविष्यत्काले एतस्य शत्रवः ये सन्ति ते सर्वे क्षीणाः भविष्यन्ति। तद् क्षीणत्वं सूचयति इव, एषः कवेः कल्पना। तत् क्षीणत्वं सूचयति इव अस्याः अङ्गाङ्गेषु क्षीणत्वम् आसीत्। तर्हि अस्यां न यतः वर्धिष्णुः भुवनगुरुः विवेश, यतः वर्धिष्णुः भुवनगुरुः विवेश, अतः अस्यां गुर्विणी इति वाणी सार्था व्यजयत। कथमभवत् वा? यतः वर्धिष्णुः भुवनगुरुः विवेश, अतः अस्यां गुर्विणी इति वाणी सार्था व्यजयत। तो द्वितीयं वाक्यम्, अथ अङ्गानां कृशतां विलोक्य, अन्येषाम् अङ्गानां कृशत्वं दृष्ट्वा लोकः, लोकः नाम जनः, सः भुवि परेषु क्षीणत्वं भावि, भावि नाम भविष्यति इत्यर्थः। परेषु क्षीणत्वं भावि इति बुबुधे। भुवि नाम भूलोके, परेषु क्षीणत्वं भावि, क्षीणत्वं भविष्यति इति बुबुधे अचिन्तयत्। अंशद्वयमस्ति, तत्र वाक्यद्वयमस्ति। वाक्यद्वयमपि एतेन प्रकारेण तस्य तात्पर्यम्। सार्था अस्यां, सार्थास्यां सवर्णदीर्घसन्धिः। गुर्विणी इति गुर्विणीति सवर्णदीर्घसन्धिः। वर्धिष्णुः
भुवनगुरुः वर्धिष्णुर्भुवनगुरुः विसर्गसन्धिः रेफः भुवनगुरुः यतः भुवनगुरुर्यतः विसर्गसन्धिः रेफः यतः विवेश यतो विवेश विसर्गसन्धिः उकारः गुणः अनन्तरं नास्ति एतावन्तः एव सन्धयः अत्र एतदेकं ज्ञातव्यं गुर्विणी विग्रहवाक्यं कथं गुरुः अस्याम् अस्ति इति गुर्विणी अस्य अस्यां द्वयमपि भवति अत्र तु अस्याम् इति स्वीकरणीयम् अस्याः षष्ठीविभक्ति अपि वक्तुं शक्यते गुरुः अस्याम् अस्ति इति गुर्विणी स्वीकरणीयं वर्धिष्णुः भुवनगुरुः प्रसिद्धशब्दः भुवनस्य भुवनानां गुरुः भुवनगुरुः विवेश अत्रापि लिट्लकारः विषधातुः पठामः तर्हि सर्वे शब्दाः ज्ञाताः सार्थास्यां यजयत गुर्विणीति वाणी वर्धिष्णुर्भुवनगुरुर्यतो विवेश अंगानामथ कृशतां विलोक्य लोकः क्षीणत्वं भुवि बुबुधे परेषु भावी भर्ता पुंसवनमथो शुभेन्हि चक्रे सीमन्तं सह शिवगुरुर्मुदा विधिज्ञः गर्भस्वोऽप्यथ ववृधे तदीयचेतो हर्षेण प्रतिदिवसं सरोरुहाक्ष्याः भर्ता पुंसवनम् अथो अथो इत्येव एकम् अव्ययम् शुभे अन्हि चक्रे सीमन्तं सः शिवगुरुः मुदा विधिज्ञः गर्भः सः अपि अथ सोऽप्यथ कथं विभागः सः अपि अथ ववृधे तदीयचेतः हर्षेण प्रतिदिवसं सरोरुहाक्ष्याः आर्याम्बा गर्भवती अभवत् तस्याः गर्भावस्थायाम् अनन्तरं क्रमशः केचन संस्काराः करणीयाः भवन्ति षोडश संस्काराः इति श्रुतवन्तो वा केचन संस्काराः भवन्ति षोडश संस्काराः मरणात् पूर्वमपि संस्काराः करणीयाः भवन्ति अनन्तरमपि संस्काराः करणीयाः भवन्ति तेषु कदा कदा कः कः संस्कारः करणीयः इति सर्वं विधिं शिवगुरुः जानाति अतः शिवगुरुः अस्ति विधिज्ञः विधिं जानाति तादृशः शिवगुरुः अस्ति विधिज्ञः सः तस्याः पत्न्याः पुंसवनं प्रथमं कारितवान् एकः संस्कारः भवति पुंसवनं पुंसवनम् इति कश्चन संस्कारः वस्तुतः एवमस्ति इति पुमान् सूयताम् इति इच्छया यः संस्कारः क्रियते सः पुंसवनम् इति कथ्यते इत्युक्ते यः भविष्यति गर्भे विद्यमानः पुत्रः एव भवतु इति कश्चन संस्कारः क्रियते महिलावादिनः आक्षेपं न कुर्युः क्रमः तथा अस्ति पुंसवनम् इत्युक्ते पुमान् सूयताम् इति बुद्ध्या कश्चन संस्कारः क्रियते अतः सः पुंसवनं भर्ता शुभे अन्हि चक्रे शुभे अन्हि शुभे दिने सः पुंसवन संस्कारं कृतवान्
अनन्तरं सीमन्तम् एतत्तु प्रसिद्धमस्ति नाम सीमन्तसंस्कारं प्रायशः इदानीमपि कुर्वन्ति किन्तु सीमन्तसंस्कारस्तु इदानीं तु सा यद्यद् खादितुम् इच्छति सर्वं कृत्वा दातव्यम् इति वदन्ति नाम इदानीं कन्नडे बैकेमने इति शब्दम् उक्त्वा तादृशं कुर्वन्ति किन्तु तत्रापि वस्तुतः सीमन्तोन्नयनम् इति वदन्ति सीमन्तस्य एवं करणम् इति संस्कारः अपि संस्कारः सीमन्तसंस्कारः सीमन्तसंस्कारमपि सः मुदा चक्रे मुदा सन्तोषेण मुदा सः कृतवान् तात्पर्यं किं क्रमशः यः यः संस्कारः करणीयः अस्ति तं सर्वमपि संस्कारं शिवगुरुः चक्रे कथं चक्रे सः विधिज्ञः विधिं जानाति सः कस्मिन् मासे किं करणीयं सम्यक् जानाति आदौ सः पुंसवनं कृतवान् अनन्तरं सीमन्तमपि कृतवान् तर्हि शुभे अह्नि भर्ता नाम अस्याः भर्ता पुंसवनम् अथो सीमन्तञ्च सः भर्ता शिवगुरुः तत्र अन्वयः मुदा सः चक्रे कृतवान् अथवा एवं कुर्मः शिवगुरुः इति विशेष्यं सः विधिज्ञः शिवगुरुः अथवा विधिज्ञः सः भर्ता शिवगुरुः समीचीनम् अथो शुभे अह्नि पुंसवनम् अनन्तरं सीमन्तं मुदा चक्रे सन्तोषेण कृतवान् अनन्तरं गर्भः सोऽपि अथ ववृधे अथ अनन्तरम् अस्याः गर्भः ववृधे अवर्धत गर्भः अवर्धत पश्यन्तु अत्र गर्भः सोऽपि अथ इत्यस्ति अथ इति एकम् अव्ययमस्ति भर्ता पुंसवनमथो इति अथो इति ओकारान्तः एकः शब्दोऽपि अस्ति तदपि अव्ययम् अथो इत्यपि अस्ति अथ इत्यपि अस्ति अतः इति अन्यदव्ययमपि अस्ति अर्थः समानः अथो इत्यस्य अथ इत्यस्य च अर्थः समानः किन्तु भिन्नम् अव्ययद्वयम् अतः अत्र पदविभागसमये भर्ता पुंसवनम् अथः शुभे इति न करणीयम् अथो इत्येव तदव्ययम् अतः भर्ता पुंसवनम् अथो शुभे अह्नि चक्रे सीमन्तं सः शिवगुरुः मुदा विधिज्ञः तदनन्तरं गर्भः सः अपि अथ ववृधे अथ अनन्तरं तस्याः गर्भः अवर्धत ववृधे केवलं गर्भः न अवर्धत कविः लिखति तदीयचेतः अपि प्रतिदिवसं हर्षेण ववृधे तस्याः चेतः अन्तरङ्गमनः अस्ति किल तदपि प्रतिदिनं बृहत् बृहत् अभवत् कस्याः इति चेत् आर्याम्बायाः इति वक्तुमत्र शब्दः अस्ति सरोरुहाक्ष्याः सरोरुहं नाम कमलं सरसि रोहति इति सरोरुहं कमलं सो कमले इव तस्याः अक्षिणी आस्ताम् अतः सा आर्याम्बादेवी सरोरुहाक्षी तसरोरिहाक्ष्याः आर्याम्बायाः तदीयचेतः अपि हर्षेण प्रतिदिवसं ववृधे तस्याः गर्भः प्रवृद्धः अभवत् एवमेव तस्याः मनः अपि वर्धमानम् अभवत् उदरं कथं बृहत् अभवत् इति चेत् अतः अन्तः शिशुः अस्ति इति कारणतः मनः कथं प्रवृद्धम् अभवत् इति चेत् हर्षेण एवं चेतः अपि ववृधे अथ सः गर्भः ववृधे एवमेव प्रतिदिवसं हर्षेण सरोरुहाक्ष्याः चेतः अपि तदीयचेतः अपि ववृधे एवमत्रापि वाक्यद्वयमस्ति शुभेह्नि शुभे अह्नि शुभदिवसे कः सन्धिः अस्ति शुभेह्नि शुभे अह्नि शुभेह्नि पूर्वरूपसन्धिः
पूर्वरूपसन्धि अकारस्य लोपः भवति शुभे अन्हि शुभेहि शिवगुरुः मुदा शिवगुरुर्मुदा विसर्गसन्धिः विसर्गस्य रेफादेशः सोऽप्यथ वदन्तु सः अपि अथ सः अपि इत्यत्र विसर्गसन्धिः उकारः गुणः पूर्व सोऽपि अपि अथ अप्यथ एण्सन्धिः वृद्धे तदीयचेतो हर्षेण विसर्गसन्धिः उकारस्य गुणः तदीयचेतो हर्षेण प्रतिदिवसं सरोरुहाक्ष्याः तदेकं समस्तपदं जानन्तु सरोरुहे इव अक्षिणी यस्याः सा नेत्रद्वयं किल अतः द्विवचनम् आवश्यकं सरोरुहे इव अक्षिणी यस्याः सा सरोरुहाक्षी तस्याः बहुव्रीहि समासः नेत्रे नेत्रे नेत्रम् अक्षिणी अक्षिणी इति द्विवचनं कमलं कमले सरोरुहं सरोरुहे इति द्विवचनं सरोरुहे इव अक्षिणी यस्याः सा किं भावना भगिनी संशयः अस्ति वा कमलं सरोरुहम् इत्युक्ते कमलं किमर्थम् इत्युक्ते सरसि रोहति नाम सरसि उत्पद्यते कमलं तत्सरोरुहं सरोरुहाक्षिणी सा कमलाक्षी इति वदामः अम्बुजाक्षी सप्तमी अहन् शब्दः नकारान्त अहन् शब्दः अहन् अहनि अहः अहनी अहानि इति शब्दः सप्तमी अन्हि इति भवति अहन् शब्दः प्रातिपदिकम् अहन्नि तर्हि पठामः एकवारं भर्ता पुंसवनमथो शुभेन्हि चक्रे सीमन्तं स शिवगुरुर्मुदा विधिज्ञः गर्भस्सोऽप्यथ ववृधे तदीयचेतो हर्षेण प्रतिदिवसं सरोरुहाक्ष्याः तत्र प्रथमशब्दे एव मुद्रणदोषः अस्ति सद्वी नास्ति साध्वी इति भवेत् दीर्घं कुर्वन्तु साध्वी सा किल नवमेघमासि पूर्णे संलग्नेऽधिपशशि संश्रिते कुलीरे केन्द्रोच्चैः गुरुशनि भूमिसूनु सूर्यैः प्रासोष्टातिमहसं सुखेन सूनुं साध्वी सा किल नवमे अथ मासि पूर्णे संलग्ने अधिपशशि संश्रिते कुलीरे केन्द्रोच्चैः गुरुशनि भूमि सूनु सूर्यैः प्रासोष्ट अतिमहसं सुखेन सूनुम् नवमे मासे पूर्णे जाते सति यदा नवमासाः पूर्णाः अभवन् तदनन्तरं सा पुत्रं प्रसूतवती तस्मिन् समये ग्रहगतिः कथम् आसीत् इति अस्मिन् श्लोके वर्णितमस्ति ज्योतिषम् एकेपि जानन्ति चेत् ते सम्यक् अवगन्तुं शक्नुवन्ति ममापि तद्विषये अधिकं ज्ञानं नास्ति अतः विद्यमानं केवलं वदामि कथम् आसीत्
इत्युक्ते शङ्कराचार्यस्य जन्मपत्रं कीदृशम् आसीत् इति चेत् अत्र वर्णितमस्ति। साध्वी सा, साध्वी पतिव्रता, सती साध्वी पतिव्रता इति अमरकोशः। सा का साध्वी आर्याम्बा नवमे मासि पूर्णे। मास शब्दस्य विषये मास मासो मासः इति सकारान्तशब्दः अपि अस्ति, मासः मासौ मासाः इति अकारान्तशब्दोऽपि अस्ति। अत्र विद्यमानः सकारान्तशब्दः। मास शब्दस्य सप्तमी विभक्ति एकवचनं भवति मासि। मास शब्दः चेत् सप्तमी विभक्ति एकवचनं भवति मासे इति भवति। तर्हि अत्र विद्यमानः शब्दः अर्थः समानः, अत्र विद्यमानः मास शब्दः। नवमे मासि इत्युक्ते नवमे मासे पूर्णे जाते सति। नवमासाः पूर्णाः भवेयुः, अनन्तरं सन्ततिः भवति। अथ नवमे मासि पूर्णे सति सा साध्वी सुखेन सूनुं प्रासोष्ट। अन्तिमपङ्क्तौ अस्ति, पश्यतु। पुत्रं प्रसूतवती, कष्टेन न, सुखेन सा सूनुं, सूनुः पुत्रः, सुखेन सूनुं प्रासोष्ट, प्रसूतवती, प्रासोष्ट। तद् क्रियापदविषये अनन्तरं वदामि। प्रासोष्ट नाम प्रसूतवती। कदा प्रसूतवती? नवमे मासे पूर्णे जाते सति सा पुत्रं सुखेन प्रसूतवती। तदा संलग्ने, उत्तमे लग्ने, संलग्ने, राशीनामुदयो लग्नम् इति अमरकोशे अस्ति। तत् कः राशिः कदा आरभ्यते इत्यादि किमपि उक्तवान् किल, ज्योतिषविषये अधिकं न जानामि। योग्ये लग्ने अधिपशशि संश्रिते, तस्य लग्नस्य अधिपः कः आसीत् इति चेत् शशि। शशि नाम चन्द्रः। चन्द्रः तं लग्नम् आश्रितवान् आसीत्। संलग्ने अधिपशशि संश्रिते कुलीरे। कुलीरः नाम कर्कटकः। कर्कटकमासः इति वदन्ति किल, कर्कटकलग्ने इत्यर्थः। कर्कटके कुलीरे अधिपशशि संश्रिते सति नाम कर्कटकलग्नः, तद् चन्द्रम् आश्रितवान् आसीत्। तथा अहम् अधिकं न जानामि, ज्योतिषविषये अधिकं न जानामि। एतावन्तम् अर्थं गृह्णन्तु। किं तत् कर्कटकलग्ने, तत्र पुनः तत्र चन्द्रः तत्र अधिपः आसीत् तस्मिन् समये। अनन्तरं केन्द्रोच्चैः गुरु शनि भूमि सूनु सूर्यैः। तो सामान्यतः भवन्तः जन्मपत्रं पश्यन्ति चेत् कदाचित् श्रुतवन्तः स्युः, जननसमये केचन ग्रहाः उच्चाः भवन्ति, केचन ग्रहाः नीचाः भवन्ति। अत्यन्तं महान् पुरुषः जातः चेत् तदा बहवः ग्रहाः उच्चस्थितिं प्राप्तवन्तः भवन्ति। श्रीरामस्य तादृशमासीत्। शङ्कराचार्यस्य जननसमये गुरुः शनिः भूमिसूनुः, भूमिसूनुः नाम भूमिपुत्रः अंगारकः, तदनन्तरं सूर्यः, एते चत्वारः अपि उच्चस्थाने आसन्। सामान्यतः अन्येषां सर्वेषां जन्मस्थाने एकः ग्रहः उच्चस्थाने भवति, कदाचित् एकः वा द्वौ वा, अन्ये सर्वे नीचस्थाने भवन्ति। महापुरुषाः चेत् बहवः ग्रहाः उच्चस्थाने भवन्ति। अतः इदानीं गुरुः शनिः भूमिसूनुः, भूमिसूनुः नाम अंगारकः, पुनः सूर्यः, एतैः सर्वैः केन्द्रोच्चैः उच्चस्थाने आसन्। उक्तवान् किल, ज्योतिषविषये अधिकं न जानामि इति। अतः तस्मिन् समये एते सर्वेपि उच्चस्थाने आसन्। एते चत्वारः ग्रहाः, गुरुः शनिः अंगारकः सूर्यः, एते चत्वारः ग्रहाः उच्चस्थाने आसन्। तस्मिन् समये शुभे लग्ने सुखेन अतिमहसं सुखं प्राशोष्ट।
कीदृशं पुत्रम् इति चेत् अतिमहसं, महः नाम तेजः, अत्यन्तं तेजस्विनं पुत्रम्, अतिमहसम्, अत्यन्तं तेजस्विनं पुत्रं सा सूनुं पुत्रं सा प्रासोष्टा प्रसूतवती। तर्हि पुनः अन्वयं वदामि, आश्रितवती सति इदानीम् अधिपशशि संस्कृते कुलीरे, कुलीरः नाम कर्कटकः, कर्कटके किं तत् शशिनम् आश्रितवत् आसीत् कर्कटकः इत्युक्ते तस्मिन् लग्ने चन्द्रोपि तत्र आसीत् इति मन्ये, उक्तवान् ज्योतिषं सम्यक् न जानामि इति। अतः कुलीरे अधिपशशि संश्रिते सति, कुलीरः नाम एषः कर्कटकः यदा चन्द्रग्रहम् आश्रितवान् आसीत् वा तस्मिन् समये योग्ये लग्ने संलग्ने केन्द्रोच्चैः गुरु शशि गुरु शनि भूमि सूनु सूर्यैः केन्द्रोच्चैः अतिमहसं सूनुं सुखेन प्रासोष्ट, अत्यन्तं तेजस्विनं पुत्रं सा सुखेन प्रसूतवती। नवमेथ सन्धिः अस्ति, नवमे अथ नवमेथ कः सन्धिः? पूर्वरूपसन्धिः। अकार एवं चिह्नम् अस्ति चेत् पूर्वरूपम् इति निश्चितं तद् न वा? पूर्वरूपसन्धिः नवमे अथ नवमेथ संलग्नेऽधिप, अत्रापि संलग्ने अधिप पूर्वरूपसन्धिः। केन्द्रोच्चैर्गुरु विसर्गसन्धिः रेपः अस्ति। प्रासोष्ट अतिमहसं, प्रासोष्टातिमहसं सवर्णदीर्घसन्धिः अस्ति। तत्र प्रासोष्ट जानन्तु, अनन्तरं पुनः प्रश्नपत्रे अस्ति, आवश्यकं चेत् पुनः लेखयामि। तत्र शून् इति धातुः अस्ति, सूयते, सूयते इत्युक्ते मडयुक्ताळे इत्यर्थे सूयते इति लट्लकारे प्रयोगः भवति, सूयते। तस्य असूयता लङ्लकारे रूपं भवति। एतद् प्रासोष्ट इति लुङ्लकारस्य रूपम्, असोष्ट इति प्र इति उपसर्ग, प्र उपसर्गपूर्वक सूञ् धातुः शून् शु सु वेदः भवति, तत् चिन्ता नास्ति। तस्य लुङ्लकारे प्रथमपुरुषे एकवचनं, प्रसूतवती इति अर्थं गृह्णन्तु पर्याप्तम्। पठामः एकवारं तर्हि। साध्वी सा किल नवमेधमासि पूर्णे, संलग्नेऽधिपशशि संश्रिते कुलीरे, केन्द्रोच्चैर्गुरुशनि भूमि सूनु सूर्यैः, प्रासोष्टातिमहसं सुखेन सूनुम्,